अथाष्टमोऽध्यायः। मैत्रेय उवाच। सत्सेवनीयो बत पूरुवंशो यल्लोकपालो भगवत्प्रधानः बभूवितेहाजितकीर्तिमालां पदे पदे नूतनयस्य भीक्ष्णम् सोऽहं नृणां क्षुल्लसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाह साक्षात् भगवान् ऋषिभ्यः आसीनमुर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्ठसत्त्वं विवित्सवस्तत्त्वमतः परस्य कुमारमुख्यमुनयोन्वपृच्छन् स्वमेव धिष्ण्यं बहुमानयन्तं यं वासुदेवाभिधमामनन्ति प्रत्यग्धृताक्षाम्बुजकोशमीश दुर्मीलयन्तं विबुधोदयाय स्वर्धुन्युदार्द्रैः स्वजटाकलापैः रूपस्पृशन्तश्चरणोपधानम् पद्मं यदर्चन्त्य हि राजकन्याः सप्रेमनानाबलिभिर्वरार्थाः मुहुर्गृह्णन्तो वचसानुरागस्खलत्पदेनासकृतानि तज्ज्ञाः किरीटसाहस्रमणिप्रवेक प्रद्योतितोद्दामफणासहस्रम् प्रोक्तं किलैतद्भगवत्तमेन निर्वृत्तिधर्माभिरताय तेन सनत्कुमाराय स चाह पृष्टः साङ्ख्यायनायाङ्गधृतव्रताय साङ्ख्यायनः पारमहंसमुख्यो विवक्षमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवेन्विताय पराशरायश्च बृहस्पतिश्च प्रोवाच मह्यं सदयालुरुक्तो मुनिः पुलस्तेन पुराणमाद्यं सोऽहं तवैतत्कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय उदाप्लुतं विश्वमिदं तदासीद् यन्निद्रयामीलितदृङ्ग्यमीलयत् अहीन्द्रतल्पेऽधिशयान एकः कृतक्षणः स्वात्मरतौ निरीहः स्वन्तः शरीरेऽर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयाणः उवाच तस्मिन् सलिले पदे स्वे यथा नलो दारुणिरुद्धवीर्यः चतुर्युगानां च सहस्रमप्सु स्वपन् स्वयोदीरितया स्वशक्त्या कालाख्यया साधितकर्मतन्त्रो लोकानपीतान् ददृशे स्वदेहे तस्यार्धसूक्ष्माभिनिविष्टदृष्टेरन्तर्गतोऽर्थोरजसातनीयान् गुणेन कालानुगतेन विद्धः शोष्यस्तदाभिद्यतनाभिदेशात् स पद्मकोशः सहसोदतिष्ठत् कालेन कर्म प्रतिबोधनेन स्वारोचिषा तत्सलिलं विशालं विद्योतयन्नर्क इवात्मयोनिः तल्लोकपद्मं स एव विष्णुः प्राविविशत् सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विधाता स्वयंभुवं यं स्म वदन्ति सोऽभूत् तस्यां स चाम्भोरुहकर्णिकायामवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि विवृत्तनेत्रश्चत्वारि लेभेनुदिशं मुखानि तस्माद्युगान्तश्वसनावघूर्ण जलोर्मिचक्रात् सलिलाद्विरूढम् उपाश्रितः कञ्जमुलोकतत्त्वं नात्मानमद्धा विददाति देवः क एष योऽसावहमब्जपृष्ठ एतत् कुतो वाब्जमनन्यदप्सु अस्ति हि यधस्ताधिय किञ्चनैतद् अधिष्ठितं यत्र सतानुभाव्यं स इत्थमुद्वीक्ष्य तदब्जनाल नाडीभिरन्तर्जलमाविवेश नार्वाग्गतस्तत्खरनालनाल नाभिं विचिन्वस्तदविन्दताजः तमस्य पारे विदुरात्मसर्गं विचिन्वतो भूत्सुमहास्त्रिणेमिः यो देहभाजां भयमीरयाणः परीक्षिणोत्यायुरजस्य हेतिः ततो निवृत्तो प्रतिलब्धकामः स धिष्ण्यमासाद्य पुनः स देवः शनैर्जितश्वासनिवृत्तचित्तो न शीतदारूढसमाधियोगः कालेन सोजः पुरुषायुषाभिः प्रवृत्तयोगेन विरूढबोधः स्वयं तदन्तर्हृदयेव भातम् अपश्यतापश्यतयन्न पूर्वं मृणालगौरायतशेषभोग पर्यङ्क एकं पुरुषं शयानं फणातपत्रायुतमूर्धरत्न द्युभिर्हतध्वान्तयुगान्ततो ये प्रेक्षां क्षिपन्तं हरितोपलाद्रेः सन्ध्याभ्रनीवेरुरुक्ममूर्ध्नः रत्नोदधारौषधि सौमनस्य वनस्रजो वेणुभुजाङ्घ्रिपाङ्घ्रेः आयामतो विस्तरतः स्वमान देहेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणांशुकानां कृतश्रियापाश्रितवेषदेहं पुंसां स्वकामाय विविक्तमार्गैरभ्यर्चितां कामदुघाङ्घ्रिपद्मं प्रदर्शयन्तं कृपयानखेन्दु मयूखभिन्नाङ्गुलिचारुपत्रं मुखेन लोकार्तिहरस्मितेन परिस्फुरत्कुण्डलमण्डितेन शोणायितेनाधरबिम्बभासा प्रत्यर्हयन्तं सुनसेन सुभ्रवा कदम्बकिञ्जल्कपिशङ्गवाससा स्वलङ्कृतं मेखलया नितम्बे हारेण चानन्तधनेन वत्स श्रीवत्सवक्षः स्थलवल्लभेन परार्घ्यकेयूरमणिप्रवेक पर्यस्तदोर्दण्डसहस्रशाखम् अव्यक्तमूलं भुवनाङ्घ्रिपेन्द्र
महीन्द्रभोगैरधिवीतवल्शं चराचरौको भगवन्महीध्र महीन्द्रबन्धुं सलिलोपगूढं किरीटसाहसहिरण्यशृङ्ग माविर्भवत्कौस्तुभरत्नगर्भं निवीतमाम्नाय मधुव्रतश्रिया स्वकीर्तिमय्या वनमालया हरिं सूर्येन्दु वायुवग्न्यगमं त्रिधामभिः परिक्रमत्प्राधनिकैर्दुरासदं तह्रियेव तन्नाभिसरः सरोज मात्मानमम्बः श्वसनं वियच्च ददर्श देवो जगतो विधाता नातः परं लोकविसर्गदृष्टिः सकर्मबीजं रजसोपरक्तः प्रजाः शिशिक्षन् यदेव दृष्ट्वा अस्तौ द्विसर्गाभिमुखस्तमीड्य मव्यक्तवर्त्मन्यभिवेशितात्मा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे अष्टमोऽध्यायः। श्रीकृष्णार्पणमस्तु।